ओम श्री परमात्मने नमः। अथ प्रथमोऽध्यायः। अथातो ज्वरनिदानं व्याख्यास्यामः इति स्माह भगवान् आत्रेयः। इह खलु हेतुः निमित्तम् आयतनं कर्ता कारणं प्रत्ययः समुत्थानं निदानम् इति अनर्थान्तरम्। तत्त्रिविधम् असात्मेन्द्रियार्थसंयोगः प्रज्ञापराधः परिणामश्चेति। अतः त्रिविधा व्याधयः प्रादुर्भवन्ति। आग्नेयाः सौम्याः वायव्याश्च द्विविधाश्चापरे राजसाः तामसाश्च। तत्र व्याधिः आमयः गदः आतङ्कः यक्ष्मा ज्वरः विकारः रोगः इति अनर्थान्तरम्। तस्य उपलब्धिः निदान पूर्वरूप लिंगोपशय संप्राप्तितः। तत्र निदानं कारणम् इति उक्तम् अग्रे। पूर्वरूपं प्रागुत्पत्ति लक्षणं व्याधेः प्रादुर्भूतलक्षणं पुनर्लिङ्गम्। तत्र लिङ्गम् आकृतिः लक्षणं चिह्नं संस्थानं व्यञ्जनं रूपम् इति अनर्थान्तरम्। उपशयः पुनः हेतु व्याधि विपरीतानां विपरीतार्थकारिणां चौषधाहार विहाराणाम् उपयोगः सुखानुबन्धः। संप्राप्तिः जातिरागतिरित्यनर्थान्तरं व्याधेः। सा संख्या प्राधान्य विधि विकल्प बल काल विशेषैः भिद्यते। संख्या तावद् यथा अष्टौ ज्वराः पञ्च गुल्माः सप्त कुष्ठानि एवम् आदिः। प्राधान्यं पुनर्दोषाणां तरतमाभ्याम् उपलभ्यते। तत्र द्वयोस्तरः त्रिषु तम इति। विधिर्नाम द्विविधा व्याधयो निजागन्तुभेदेन त्रिविधास्त्रिदोषभेदेन चतुर्विधाः साध्यासाध्य मृदुदारुणभेदेन समवेतानां पुनर्दोषाणाम् अंशांश बलविकल्पो विकल्पोऽस्मिन्नर्थे। बलकालविशेषः पुनः व्याधीनां ऋत्वहोरात्राहार कालविधिविनियतो भवति। तस्मात् व्याधिन् भिषक् अनुपहत सत्त्वबुद्धिः हेत्वादिभिः भावैः यथावद् अनुबुध्येत इति अर्थसंग्रहो निदानस्थानस्य उद्दिष्टो भवति। तं विस्तरेणोपदिशन्तो भूयस्तरमतोऽनुव्याख्यास्यामः। तत्र प्रथमत एव तावद् आद्यान् लोभाभिद्रोह कोपप्रभवान् अष्टौ व्याधीन् निदानपूर्वेण क्रमेण व्याख्यास्यामः। तथा सूत्रसंग्रहमात्रं चिकित्सायाः। चिकित्सितेषु चोत्तरकालं यथोपचितविकाराननुव्याख्यास्यामः। इह खलु ज्वर एवादौ विकाराणाम् उपदिश्यते तत्प्रथमत्वात् शारीराणाम्। अथ खलु अष्टाभ्यः कारणेभ्यो ज्वरः सञ्जायते मनुष्याणाम्। तद्यथा वातात् पित्तात् कफात् वातपित्ताभ्यां वातकफाभ्यां पित्तकफाभ्यां वातपित्तकफेभ्यः आगन्तोः अष्टमात् कारणात्। तस्य निदान पूर्वरूप लिंगोपशय विशेषाननुव्याख्यास्यामः। रूक्ष लघु शीत वमन विरेचनास्थापन शिरोविरेचनातियोग व्यायाम वेग संधारणानशनाभिघात व्यवायोद्वेग शोक शोणितातिशेक
जागरण विषम शरीर न्यासेभ्योतिसेवितेभ्यो वायुः प्रकोपम् आपद्यते स यदा प्रकुपितः प्रविश्यामाशयम् ऊष्मणा सह मिश्रीभूयाद्यमाहार परिणामधातुं रसनामानम् अन्ववेत्य रसस्वेदवहानि श्रोतांसि पिधायाग्निम् उपहत्य पक्तिस्थानात् ऊष्माणं बहिर्निरस्य केवलं शरीरम् अनुप्रपद्यते तदा ज्वरम् अभिनिर्वर्तयति तस्येमानि लिङ्गानि भवन्ति तद्यथा विषमारम्भ विसर्गित्वम् ऊष्मणो वैष्म्यं तीव्रतनुभावानवस्थानानि ज्वरस्य झरणान्ते दिवसान्ते निशान्ते घर्मान्ते वा ज्वरस्याभ्यागमनम् अभिवृद्धिर्वा विशेषेण परुषारुणवर्णत्वं नखनयनवदनमूत्रपूरिषत्वचामत्यर्थं कृप्तिभावश्च अनेकविधोपमाश्चलाचलाश्च वेदनास्तेषां तेषाम् अङ्गावयवानां तद्यथा पादयोः सुप्तता पिण्डिकयोरुद्वेष्टनं जानुनोः केवलानां च सन्धीनां विश्लेषणम् ऊर्वोः सादः कटी पार्श्व पृष्ठ स्कन्ध बाह्वंसोरसां च भग्न रुग्ण मृदित मथित चटितावपाटितावन्नुन्नत्वम् इव हन्वोश्चाप्रसिद्धिः स्वनश्च कर्णयोः शङ्खयोर्निस्तोदः कषायास्यता आश्यवैरस्यं वा मुखतालुकण्ठशोषः पिपासा हृदयग्रहः शुष्कच्छर्दिः शुष्ककासः क्षवथूद्गारविनिग्रहः अन्नरसखेदः प्रसेकारोचकाविपाकाः विषादजृम्भाविनामवेपथु श्रमभ्रमप्रलाप प्रजागर रोमहर्षदन्तहर्षाः उष्णाभिप्रायता निदानोक्तानाम् अनुपशयो विपरीतोपशयश्चेति वातज्वरस्य लिङ्गानि भवन्ति उष्णाम्ललवणक्षारकटुकाजीर्णभोजनेभ्योऽतिसेवितेभ्यस्तथा तीक्ष्णातपाग्निसन्तापश्रमक्रोधविषमाहारेभ्यश्च पित्तं प्रकोपम् आपद्यते तद्यदा प्रकुपितम् आमाशयात् ऊष्माणम् उपसृज्याद्यमाहार परिणामधातुं रसनामानमन्ववेत्य रसस्वेदवहानि श्रोतांसि पिधाय द्रवत्वात् अग्निम् उपहत्य पक्तिस्थानात् ऊष्माणं बहिर्निरस्य प्रपीडयत् केवलं शरीरम् अनुप्रपद्यते तदा ज्वरम् अभिनिर्वर्तयति तस्येमानि लिङ्गानि भवन्ति तद्यथा युगपत् एव केवले शरीरे ज्वरस्याभ्यागमनम् अभिवृद्धिर्वा भुक्तस्य विदाहकाले मध्यन्दिनेऽर्धरात्रे शरदी वा विशेषेण कटुकास्यता घ्राणमुखकण्ठोष्ठतालुपाकः तृष्णा मदो भ्रमो मूर्छा पित्तर्छर्दनम् अतिसारः अन्नद्वेषः सदनं खेदः प्रलापः रक्तकोठा विनिर्वृत्तिः शरीरे हरितहारिद्रवत्वं नखनयनवदनमूत्रपूरीषत्वचाम् अत्यर्थम् ऊष्मणस्तीव्रभावः अतिमात्रं दाहः शीताभिप्रायता निदानोक्तानुपशयो विपरीतोपशयश्चेति पित्त
तज्ज्वरलिङ्गानि भवन्ति। स्निग्ध गुरु मधुर पिच्छिल शीताम्ल लवण दिवा स्वप्न हर्षा व्यायामेभ्यो तिसेवितेभ्यः श्लेष्मा प्रकोपम् आपद्यते। स यदा प्रकुपितः प्रविश्यामाशयमूष्मणा सह मिश्रीभूयाद्यमाहारपरिणामधातुं रसनामानम् अन्ववेत्य रसस्वेदवहानि स्रोतांसि पिधायाग्निम् उपहत्य पक्तिस्थानात् ऊष्माणं बहिर्निरस्य प्रपीडयन् केवलं शरीरम् अनुप्रपद्यते। तदा ज्वरम् अभिनिर्वर्तयति। तस्येमानि लिङ्गानि भवन्ति। तद्यथा युगपद् एव केवले शरीरे ज्वरस्याभ्यागमनम् अभिवृद्धिर्वा भुक्तमात्रे पूर्वाणे पूर्वरात्रे वसन्तकाले वा विशेषेण। गुरुगात्रत्वम् अनन्नाभिलाषः श्लेष्मप्रशेकः मुखमाधुर्यं म्रल्लासः हृदयोपलेपः स्तिमितत्वं छर्दिः मृद्वग्निता निद्राधिक्यं स्तम्भः तन्द्रा कासः श्वासः प्रतिश्यायः शैत्यं श्वेत्यं च नखनयनवदनमूत्रपुरीषत्वचाम् अत्यर्थं च शीतपीडका भृशम् अङ्गेभ्य उत्तिष्ठन्ति। उष्णाभिप्रायता निदानोक्तानुपशयो विपरीतोपशयश्च इति श्लेष्मज्वरलिङ्गानि भवन्ति। विषमासनादनशनादन्न परिवर्ताद्ऋतुव्यापत्तेरसात्म्यगन्धोपघ्राणात् विषोपहतस्य च उदकस्योपयोगाद्गरेभ्यो गिरीणां चोपश्लेषात् स्नेहस्वेदवमनविरेचना स्थापनानुवासन शिरोविरेचनानाम् अयथावत् प्रयोगात् मिथ्यासंसर्जनाद्वा स्त्रीणां च विषमप्रजननात् प्रजातानां च मिथ्योपचारात् यथोक्तानां च हेतूनां मिश्रीभावात् यथा निदानं द्वन्द्वानाम् अन्यतमः। सर्वे वा त्रयो दोषा युगपत् प्रकोपम् आपद्यन्ते। ते प्रकुपितास्तयैवानुपूर्व्या ज्वरम् अभिनिर्वर्तयन्ति। तत्र तथोक्तानां ज्वरलिङ्गानां मिश्रीभावविशेषदर्शनात् द्वान्द्विकमन्यतमं ज्वरं सान्निपातिकं वा विद्यात्। अभिघाताभिषङ्गाभिचाराभिशापेभ्य आगन्तुर्हि व्यथा पूर्वोष्टमो ज्वरो भवति। स किञ्चित्कालम् आगन्तुः केवलो भूत्वा पश्चाद्दोषैः अनुबध्यते। तत्राभिघातजो वायुना दुष्टशोणिताधिष्ठानेन अभिषङ्गजः पुनर्वातपित्ताभ्याम् अभिचाराभिशापजौ तु सन्निपातेनानुबध्येते। स सप्तविधात् ज्वरात् विशिष्टलिङ्गोपक्रमसमुत्थानत्वात् विशिष्टो वेदितव्यः। कर्मणा साधारणेन चोपचर्यते इति अष्टविधा ज्वरप्रकृतिरुक्ता। ज्वरस्तु एक एव सन्तापलक्षणः। तम् एवाभिप्राय विशेषात् द्विविधम् आचक्षते निजागन्तु विशेषाच्च। तत्र निजं द्विविधं त्रिविधं चतुर्विधं सप्तविधं च आहुः विषजो वातादिविकल्पात्। तस्येमानि पूर्वरूपाणि भवन्ति। तद्यथा मुखवैरस्यं गुरुगात्रत्वम् अनन्नाभिलाषः
चक्षुषोः आकुलत्वम् अश्रुवागमनं निद्राधिक्यम् अरतिः जृम्भा विनामः वेपथुः श्रमभ्रमप्रलापजागरणरोमहर्षदन्तहर्षाः शब्दशीतवातातपसस्त्वासहत्वम् अरोचकाविपाकौ दौर्बल्यम् अंगमर्दः सदनम् अल्पप्राणता दीर्घसूत्रता आलस्यम् उचितस्य कर्मणो हानिः प्रतीपता स्वकार्येषु गुरूणां वाक्येष्वभ्यसूया बालेभ्यः प्रद्वेषः स्वधर्मेष्वचिन्ता माल्यानुलेपनभोजनपरिक्लेशनं मधुरेभ्यश्च भक्ष्येभ्यः प्रद्वेषः अम्ल लवण कटुकप्रियता च इति ज्वरस्य पूर्वरूपाणि भवन्ति प्राक्सन्तापात् अपि चैनं सन्तापार्थम् अनुबध्नन्ति इति एतानि एकैकशः ज्वरलिङ्गानि व्याख्यातानि भवन्ति विस्तरसमासाभ्यां। ज्वरस्तु खलु महेश्वरकोपप्रभवः सर्वप्राणभृतां प्राणहरः देहेन्द्रियमनस्तापकरः प्रज्ञाबलवर्णहर्षोत्साहरासकरः श्रमक्लममोहाहारोपरोधसञ्जननः ज्वरयति शरीराणीति ज्वरः। नान्ये व्याधयस्तथा दारुणा बहूपद्रवा दुश्चिकित्स्याश्च यथायं स सर्वरोगाधिपतिः नानातिर्यग्योनिषु च बहुविधैः शब्दैः अभिधीयते। सर्वे प्राणभृतः सज्वरा एव जायन्ते सज्वरा एव म्रियन्ते च स महामोहः। तेनाभिभूताः प्राग्दैहिकं देहिनः कर्म किंचित् अपि न स्मरन्ति। सर्वप्राणभृतां च ज्वर एवान्ते प्राणान् आदत्ते। तत्र पूर्वरूपदर्शने ज्वरादो वा हितं लघ्वशनम् अपतर्पणं वा ज्वरस्यामाशयसमुत्थत्वात् ततः कषायपानाभ्यङ्गस्नेहस्वेद प्रदेह परिषेकानुलेपन वमन विरेचनास्थापनानुवासनोपशमन नस्तः कर्म धूप धूम पानाञ्जन क्षीर भोजन विधानं च यथास्वं युक्त्या प्रयोज्यम्। जीर्णज्वरेषु तु सर्वेषु एव सर्पिषः पानं प्रशस्यते यथा स्वौषधसिद्धस्य। सर्पिः स्नेहात् वातं शमयति संस्कारात् कफं शैत्यात् पित्तम् उष्माणं च। तस्मात् जीर्णज्वरेषु सर्वेषु एव सर्पिः हितम् उदकम् इवाग्निप्लुष्टेषु द्रव्येष्वीति भवन्ति चात्र। यथा प्रज्वलितं वेश्म परिसिञ्चन्ति वारिणा नराः शान्तिम् अभिप्रेत्य तथा जीर्णज्वरे घृतं स्नेहाद्वातं शमयति शैत्यात् पित्तं नियच्छति। घृतं तुल्यगुणं दोषं संस्कारात्तु जयेत्कफं नान्यः स्नेहस्तथा कश्चित् संस्कारम् अनुवर्तते। यथा सर्पीरतः सर्पिः सर्वस्नेहोत्तमं मतं गद्योक्तो यः पुनः श्लोकैः अर्थः समनुगीयते तद्व्यक्तिव्यवसायार्थं द्विरुक्तं तन्न गर्ह्यते। तत्र श्लोकाः त्रिविधं नाम पर्यायैर्हेतुं पञ्चविधं गदं गदलक्षणपर्यायान् व्याधेः पञ्चविधं ग्रहं ज्वरम् अष्टविधं तस्य प्रकृष्टासन्नकारणं पूर्वरूपं च रूपं च भेषजं संग्रहेण च। व्याजहार ज्वरस्याग्रे निदाने विगतज्वरः भगवान् अग्निवेशाय प्रणताय पुनर्वसुः इति अग्निवेशकृते तंत्रे
चरकप्रतिसंस्कृते निदानस्थाने ज्वरनिदानं नाम प्रथमोऽध्यायः इति श्री धन्वन्तरिरर्पणमस्तु।